अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन। तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः। अखण्डविष्णुकार्यं व्यासनेन चराचरं। तत्पदं दर्शितं येन तस्मै श्रीलक्ष्मीयाय नमः।